ॐ सोमस्य मातवसं वक्ष्यग्ने वह्निं चकर्थ विदथे यजद्भिः देवाः अच्छादीः यद्युञ्जेः अद्रिं शमायेः अग्ने तन्वञ्जुषस्वाहा प्राञ्जञ्यज्ञञ्चकृमवर्धताङ्गीः समिद्भिरग्निन्नमसाधुवस्यन् दिवशशासुर्विदथा कवीनां गृत्साय चित्तवसे गातुमीषुः मयो दधे मे धीरः पूतदक्षो दिवः सुबन्धुर्जनुषा पृथिव्याः अविन्दन्नुदरशतमपस्वा अन्तर्देवासो अग्निमपसि स्वसृणाम् अवर्धयन्थ सुभगं सप्तयह्वीश्वेतञ्जज्ञानमरुषं महित्वा शिशुन्न जातमभ्यारुरश्वा देवासो अग्निञ्जनिमन्वपुष्यन् शुक्रेभिरङ्गैरज आततन्वान् क्रतुं पुनानः कविभिः पवित्रैः शोचिर्वसानः पर्यायुरपां श्रियो मिमीते बृहतीरनूनाः वव्राजासीमनदतीरदब्धा दिवो यह्वीरवसाना अनग्नाः सना अत्र युवतयः स यो नीरेकं गर्भं दधिरे सप्तवाणी स्तीर्णाः अस्य संहतो विश्वरूपा घृतस्य यो नौ स्रवथे मधूनाः अस्थुरत्र धेनवा पिन्वमाना महीदस्मस्य मातरा समीची बभ्राणः सूनो सहसो व्यद्योदधानः शुक्रारभसा वपुंषि श्चोतन्ति धारा मधुनो घृतस्य वृषा यत्र वा वृधे काः व्येनः पितुश्चिदूधर्जनुषा विवेद व्यस्य धारा असृजद्विधेनाः गुहाचरन्तं सखिभिः शिवेभिर्दिवो यह्वीभिर्न गुहा बभूवाः पितुश्च गर्भञ्जनितुश्च बभ्रे पूर्वीरेको अधयल्पीः प्यानाः वृष्णे सपत्नीषु च ये स बन्धुः उभेः अस्मै मनुष्ये निपाहि उरौ महः अनिबाधेव वर्धापो अग्नियशसः संहि पूर्वीः कृतस्य यो नावशयद्दमूना जामीनामग्निरपसि स्वसृणाः अक्रोनबभ्रिः समिथे महीनान्दिदृक्षेयः सूनवेभाः ऋजीकाः उदुश्रिया जनितायो यजानापां गर्भो नृतमो यह्वोः अग्निः अपां गर्भं दर्शतमोषधीनां वनायजानसुभगा विरूपम् देवासश्चिन्मनसा संहि जग्मुः पनिष्ठं जातं तव सन्दुवस्यन् बृहन्त इद्धानवो भाः ऋजीकमग्निं सचन्त विद्युतो न शुक्राः गुहेव वृद्धं सदसि स्वेः अन्तरपार ऊर्वेः अमृतं दुहानाः ईळे चत्वा यजमानो हविर्
भिरीलय सखित्वं सुमतिं निकामः देवैरवोमिमीहि सञ्जरित्रे रक्षा च नो दम्येभिरनीकै उपक्षेतारस्तव सुप्रणीतेः अग्ने विश्वानि धन्यादधानाः सुरेतसाश्रवसा तुञ्जमानाः अभिष्यामपृतनायूरदेवाः आदेवानामभव केतुरग्ने मन्द्रो विश्वानिकाः व्यानि विद्वान् प्रतिमर्ता अवासयोदमूना अनुदेवान् रथिरो यासि साधन् निदुरोणेः अमृतो मर्त्यानां राजा ससादविदथानि साधन् घृतप्रतीक उर्बियाः व्याद्यौदग्निर्विश्वानिकाः व्यानि विद्वान् आनोगहि सख्येभिः शिवेभिर्महान् महीभिरूतिभिः शरण्यन् अस्मेरयिं बहुलं सन्तरुत्रं सुवाचं भागं यशसङ्कृधीनाः एताते अग्ने जनिमासनानि प्रपूर्व्याय नूतनानि वोचम् महान्ति वृष्णे सवनाकृते मा जन्मञ्जन्मन्निहितो जातवेदाः जन्मञ्जन्मन्निहितो जातवेदा विश्वामित्रेभिरिध्यते अजस्राः तस्य वयं सुमतौ यज्ञियस्यापि भद्रे सौमनसेः स्यामः इमं यज्ञं सहसावन्त्वं नो देवत्राधेहि सुक्रतोरराणः प्रयंसि होतर्बृहतीरिषो नो अग्ने महिद्रविणमायजस्वाः इळामग्ने पुरुदं संसनिङ्गोः शश्वत्तमं हवमानाय साधाः स्यान्नः सूनुस्तनयो विजावाः अग्ने सा ते सुमतिर्भूत्वस्मेः